ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे श्रीलक्ष्मीवल्लभारम्भां विघ्नोमुनिमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् ॐ भूः ॐ भवः ॐ सुवः ॐ महः ॐ जनः ॐ दवः ॐ सत्यो तत्सवितर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापो ज्योतिरसोऽमृतं ब्रह्मभूर्भुवस्सवरां शुभाभ्यां शुभे शोभने मुहूर्ते श्रीमहाविष्णुराज्ञया प्रवर्तमानस्याद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मिरवर्तक्षदिग्भागे श्रीवेङ्कटाचलस्य उत्तरदिग्भागे श्रीअहोबलगरुडाचलस्य पूर्वदिग्भागे श्रीरङ्गास्य उत्तरदेशे कृष्णाकाव्ययोर्मध्यदेशे भगवदालये भगवद्भागवताचार्यचरणसन्निधौ अस्मिन् वर्तमानेन व्यावहारिकचान्द्रमानेन प्रभवादि षष्ठसंवत्सराणां मध्ये स्वस्ति श्रीविश्वावसनाम संवत्सरे दक्षिणायने वर्षऋतौ भाद्रपदमासे शुक्लपक्षे द्वादश्यां वासरः वासरस्तु बृहस्पतिवासरयुक्तायां शुभनक्षत्रशुभयोगशुभकरणे विशेषविशिष्टायां तस्यां शुभतिथवस्य देवदेवस्य भगवतो नारायणस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीयःपरे पुरुषोत्तमस्य एतरो श्रीगिरिक्षेत्रवासिनः श्रीभूनिलासमेर श्रीनिवासस्वामिनः प्रीत्यर्थमस्य हनुमानस्य आत्रेयसुगोत्रोद्भवस्य झान्सीराणीनाम्न्याः साहुकुटुम्बस्य आत्रेयसुगोत्रोद्भवस्य वेङ्कटशशीलादेवीनाम्न्याः साहुकुटुम्बस्य आत्रेयसुगोत्रोद्भवस्य लक्ष्मीकुमारीणाम्न्याः साहुकुटुम्बस्य आत्रेयसुगोत्रोद्भवस्य वेङ्कटेश्वररावनामधेयस्य साहुकुटुम्बस्य आत्रेयसुगोत्रोद्भवस्य श्रीनिवासचरणदादीनामधेयस्य धर्मपत्नी श्रीलतानाम्न्याः साहुकुटुम्बस्य आत्रेयसुगोत्रोद्भवस्य जयशङ्करधर्मानामधेयस्य धर्मपत्नी कमलादेवीनाम्न्याः साहुकुटुम्बस्य आत्रेयसुगोत्रोद्भवस्य फणकुमारशर्मनामधेयस्य धर्मपत्नी मधुशालिनीनाम्न्याः साहुकुटुम्बस्य आत्रेयसुगोत्रोद्भवस्य राजलक्ष्मीनाम्न्याः साहुकुटुम्बस्य आत्रेयसुगोत्रोद्भवस्य कुमारात्रेयनामधेयस्य धर्मपत्नी सुबहिमबिन्दूनाम्न्याः साहुकुटुम्बस्य पराशरगोत्रोद्भवस्य कृष्णकिशोरनामधेयस्य धर्मपत्नी रम्यप्रणीतानाम्न्याः साहुकुटुम्बस्य भारद्वाजसुगोत्रोद्भवस्य श्रीकरनामधेयस्य धर्मपत्नी मानसानाम्न्याः साहुकुटुम्बस्य भारद्वाजसुगोत्रोद्भवस्य श्रीरामनामधेयस्य धर्मपत्नी अनुराधानाम्न्याः साहुकुटुम्बस्य काश्यपसुगोत्रोद्भवस्य मायालक्ष्मीनाम्न्याः साहुकुटुम्बस्य काश्यपसुगोत्रोद्भवस्य शिवप्रसादनामधेयस्य धर्मपत्नी श्रीवल्लीनाम्न्याः साहुकुटुम्बस्य यवानगोत्रोद्भवस्य वेङ्कटरमेशनामधेयस्य धर्मपत्नी श्रीदेवीनाम्न्याः साहुकुटुम्बस्य वसिष्ठगोत्रोद्भवस्य शरच्चन्द्रनामधेयस्य धर्मपत्नी निहितानाम्न्याः साहुकुटुम्बस्य वल्लभगोत्रोद्भवस्य चन्द्रशेखरनामधेयस्य धर्मपत्नी सुब्रह्मण्येश्वरीनाम्न्याः साहुकुटुम्बस्य कुलकलगोत्रोद्भवस्य पट्टाभिनामधेयस्य धर्मपत्नी पद्मानाम्न्याः साहुकुटुम्बस्य विष्णुगोत्रोद्भवस्य अरुणप्रकाशनामधेयस्य धर्मपत्नी सुनीतानाम्न्याः साहुकुटुम्बस्य पुष्पालगोत्रोद्भवस्य आदिशिववरप्रसादनामधेयस्य धर्मपत्नी सत्यवाणीनाम्न्याः साहुकुटुम्बस्य नवनन्दलगोत्रोद्भवस्य अञ्जनाप्रियानाम्न्याः साहुकुटुम्बस्य विष्णुगोत्रोद्भवस्य ललितम्मानाम्न्याः साहुकुटुम्बस्य वसुप्रेणगोत्रोद्भवस्य मानकोण्डयनामधेयस्य धर्मपत्नी हञ्जम्मानाम्न्याः साहुकुटुम्बस्य पुरुडिपल्लगोत्रोद्भवस्य निरञ्जनकुमारनामधेयस्य धर्मपत्नी वेङ्कटदुर्गानाम्न्याः साहुकुटुम्बस्य सबान्धवस्य सपरिवारस्य क्षेमस्थैर्यधैर्यवीर्यविजयाभयायुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं मेतरो श्रीगिरिक्षेत्रवासिनः श्रीभूनिलासमेर श्रीनिवासस्वामिनः रञ्जपादानन्दे गोक्षेत्रे गोपूजां करिष्ये।